ଜୟ ଜଗନ୍ନାଥ, ଜୟ ଜଗନ୍ନାଥ। ଜୟ ଜଗନ୍ନାଥ। हरि हरि बोला, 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 हरि हरि। हरि बोल, हरि बोल, हरि हरि बोल, हरि हरि बोल, हरि हरि बोल। व्यसेमहिदेवहितं ददायुः सदमिन्नो शरदो अन्ति देवा जतरा नः तनो नाम पुत्रासो यत्र पितरो भवन्ति मानो मदीयारीकतर्जगन्तो सर्वं शान्ति शान्तिरशान्तिः साम शान्तिरेधि। यतो यथा समीहसे तद्वानस्य महिमातो ज्ञायांश पूरुषः पादोऽस्य विश्वः भूतानि त्रिपादस्यामृतान् दिवि त्रिपादोर्ध्वोदितपुरुषः पादोस्तेह भवत् पुनः ततो विष्णविक्रं कामस्थानसमे अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरित्यत्पश्चाद् भूमि मतो पुरः तस्मात् जना सर्वहुतरितः सामानि जगनीरे छन्दागुंसि जगनीरे तस्माद्यजु तस्मादजायत तस्मादसुवा जायन्त एकेचो भयागतः गावो जगनीरे तस्मान् तस्मात् जाता अजावयः तं जग्मे बर्हि किपिरोह्यं पुरुषं जातामग्रतः तेन देवा अयजन्त साध्या यखायस्यै यत्पुरुष मुखमासि बाहुराजन्यः कल्पयन् जलपुरुषेण हविका देव जज्ञ मतन्वता वसन्तोषासि दापरुषं यज्ञेन जज्ञमयजन्त देव तानि धर्माणि प्रथमा देह न कामहिमानाः स्वतन्त्रा।